नैव शृणोमि। Харе Кришна, какая глава у нас сейчас? 2 глава, 7 шлока. Спасибо. 2 песни. कस्तन्त्वनादृत्य परानुचिन्तां ऋते पशुत्वम् असतीं नाम युञ्ज्यात् पश्यञ्जनं पतितं वैतरण्यां स्वकर्मजान् परितापान् जुषाणम्। कस्तन्त्वना कस्तम् इत्यर्थः। कः तन्तु कः तन्तु भगवदुपासनम् अकुर्वाणस्य पशोरपि वैलक्षण्यं नास्ति। इदानीम् अस्मिन् श्लोके किमुच्यते? अस्मिन् श्लोके एतदुच्यते, मनुष्याणां कृते बुद्धिरस्ति, पशूनां कृते बुद्धिर्नास्ति। भगवद्विषयकचिन्तनां कर्तुं पशूनां समीपे तादृशी बुद्धिर्नास्ति। मनुष्याणां पुनः अयमेको विशेषः, भगवन्तं स्वीकृत्य ध्यानं कर्तुं शक्यते, चिन्तनं कर्तुं विचारं कर्तुं शक्यते। अयमेव पशोः मनुष्यस्य च विशेषो वर्तते। एवञ्च यदि मनुष्यः भगवच्चिन्तनं न करोति, ब्रह्मविषयकविचारं न करोति, तर्हि पशोः मनुष्यस्य च वैलक्षण्यं नास्ति इति उच्यते। तदेव उच्यते, कस्तन्तु अनादृत्य परानुचिन्तां नरके विगततरणत्वात् वैतरणी नाम नदी वर्तते। नरके काचित् नदी वर्तते, तस्याः नद्याः नामधेयं किं? वैतरणी इति वर्तते। वैतरणी नाम का? वैतरणी इति कुतः तस्याः नद्याः नामधेयं? नाम विगततरणत्वात् कथमपि अयोग्यैः दुष्टैः पापिष्ठैः जनैः कथमपि इयं नदी तर्तुं न शक्यते। अतः विगततरणत्वात् तरणं कर्तुं न शक्यते। अतः विगततरणत्वात् तस्याः नद्याः वैतरणी इति उच्यते। अस्माभिः भारतदेशे एवं वर्तते, तत्रापि ब्राह्मणानां वंशे एवं वर्तते। सार्ध 6 मासानन्तरं वैतरणी गोदानम् इति अस्माभिः क्रियते। यः कोऽपि मरणं गच्छति तर्हि मरणानन्तरं श्राद्धादिकं क्रियते। 10 दिनपर्यन्तं श्राद्धादिकं सर्वं क्रियते। अनन्तरं प्रतिमासं मृतपुरुषम् उद्दिश्य श्राद्धं समाचर्यते। अनन्तरं सार्ध 6 मासानन्तरं वैतरणी गोदानम् इति गोः दानं क्रियते। तद् गोदानं कुतः इति चेत्, यदि तदानीं गोः दानं क्रियते तर्हि अस्मत् पितरं वा अन्यं वा यः मृतः वर्तते तं पुनः यमभटाः तदुपरि निक्षिप्य, गवोपरि निक्षिप्य वैतरणीं तारयन्ति।
अन्यथा वैतरणी इति या नदी वर्तते तत्र न केवलं जलं भवति, तत्र अत्यन्तं दुष्टा भवति सा नदी, सर्वविधपीडनकर्त्री वर्तते। अतः तत्र यः कोऽपि पतति तर्हि महद्दुःखम् अनुभवति। अतः सार्धषण्मासानन्तरं मरणानन्तरं वैतरणीगोदानम् इति विशेषः वर्तते। सर्वैरपि वैतरणीगोदानं क्रियते हिन्दूभिः। अतः वैतरणी इति तस्याः नामधेयं किं? विगततरणत्वात् वैतरणी। कथमपि सुलभमार्गेण तस्य तरणं न कर्तुं न शक्यते इति वैतरणी। एवञ्च तदेव उच्यते अत्र पश्यन् जनं पतितं वैतरण्यां पतितं जनं दृश्यन् पश्यन् वैतरणीनद्यां बहवः पापिष्टाः अनुपसनाख्य उपासनां भगवदुपासनां ये न कुर्वन्ति तादृशाः जनाः, भगवद्भक्तिं ये न कुर्वन्ति, कृष्णस्य उपासनां ये न कुर्वन्ति, तादृग्जनाः वैतरणीनद्यां पतन्ति। एवञ्च पतितं स्वकर्मजान् स्वकृतकर्मसमुद्भूतान् परितापान्, तदेव उच्यते पतितं स्वकर्मजान् परितापान् जुषाणं। स्वकर्मजान् पूर्वस्मिन् जन्मनि यत्कर्म समाचरितं तत्कर्मजान् अर्थात् स्वकृतकर्मसमुद्भवान् परितापान्, सर्वतोदिशम् आयातान् परितापान् दुःखविशेषान् जुषाणं भुञ्जानं पुरुषं जनं गुरुशास्त्रोपदेशदृष्ट्या पश्यन् तुशब्दसूचित तादृश दुःखनिवर्तक अलं बुद्धिगोचर सुखप्रदं हरिञ्च पश्यन् तदानीं सुखप्रारब्धाद्वा कथमपि गुरूपदेशाद्वा तदानीं हरिं पश्यन् कः विवेकी तं भगवन्तम् अनादृत्य, तदेव उच्यते वैतरण्यां पतितं जनं स्वकर्मजान् परितापान् जुषाणं पश्यन् अयं पश्यति। अन्यः पुरुषः पश्यन् तत्र पश्यन् पशुत्वम् असतीं नाम युञ्ज्यात्, असतीम् अशुभां परानुचिन्ताम् इतरविषयाम् उपास्तिलक्षणां स्मृतिं युञ्ज्यात्। भगवन्तम् अनादृत्य कश्चन पुरुषः कः विवेकी? विवेकः नाम ज्ञानं। भगवज्ञानरहितपुरुषः कः? एवञ्च भगवज्ञानरहितपुरुष एव यमं करोति। भगवज्ञानविशेषरहितः पुरुषः तं विहाय अन्यः सज्जनः कः वा पुरुषः असतीं परानुचिन्ताम् उपास्तिलक्षणां स्मृतिं युञ्जात्। अर्थात् भगवन्तं श्रीकृष्णं विहाय अन्यस्य उपासनां कः वा करोति विवेकी? यः अविवेकी वर्तते स एव कुर्यात्। यः विवेकी भवति सः न करोत्येव। कुतः न करोति? स्वकीयम् एव जनं वैतरणी नद्यां पतन्तं बहु कष्टम् अनुभवन्तं तत्सर्वं पश्यन्नपि यदि कश्चन पुरुषः श्रीकृष्णस्य उपासनां न करोति चेत् सः कदापि विवेकी न भवति। अतः अविवेकी पुरुषः
कः अविवेकी यः श्रीकृष्णस्य उपासनां न करोति सः अविवेकी पुरुषः भवति स एव स्वकीयमेव जनं स्वपितरं वा मातरं वा मरणानन्तरं वैतरणीनद्यां पतन्तं बहुकष्टमनुमन्तं पश्यन्नपि इदानीं पुनः हे अहं कृष्णस्य उपासनां न करोमि इति कः वा वदति विवेके यदि वदति तर्हि सः अविवेकी एव भवति अतः यदि वदति तर्हि पशुत्वं ऋते यदि युञ्जात् तर्हि पशुरेव पशुः एवं चिन्तां न करोति पशुः एवं चिन्तां न करोति कुतः पशोः बुद्धिरेव नास्ति पशुं विहाय यदि मनुष्य यः कोऽपि कृष्णस्य उपासनाम् अकुर्वन् अन्यस्य यस्य कचित् पुरुषस्य देवस्य वा यदि उपासनां करोति तर्हि सः पशुतुल्य एव पशोः तस्य पुरुषस्य च यः कोऽपि व्यत्यासो नास्ति कुतः पशुः किं करोति एकं पशुम् आनीय पशुं प्रति दर्शयामः वयं किं तत्र पश्यतु वैतरणी नदी वर्तते बहु कष्टदायिनी नदी तर्तुम् अशक्या इयं नदी वर्तते भवदीयाः जनाः तस्यां नद्यां पतन्ति रोदनं कुर्वन्ति बहु कष्टम् अनुभवन्ति एतत् सर्वं पश्यतु इति यदि पशुं प्रति ब्रूमः सः पशुः तत्सर्वं पश्यति स्वकीयमेव जनं तत्र दुःखमापन्नं पुरुषं स्वकीयं जनं दृष्ट्वापि पशुः कृष्णस्य उपासनं न करोति कुतः न करोति सः पशुः बुद्धिर्नास्ति कृष्णः वर्तते स तु सर्वोत्तमः अस्माकं सर्वदा रक्षको वर्तते भक्त्या त्वनन्यया शक्यः अहमेवं विदोर्जुन ज्ञातुं द्रष्टुं च तत्त्वं च प्रवेष्टुं च परन्तप इत्युक्तवान् अस्ति इति कृष्णस्य विषये किमपि पशोः ज्ञानं नास्ति अतः पशुः कृष्णस्य पूजां न करोति स्मृतिं स्मरणं वा जपादिकं वा न करोति पशुः यदि वयमपि तदैव कुर्मः स्वकीयमेव जनं वैतरणीनद्यां पतन्तं वीक्ष्य बहु कष्टम् अनुभवन्तं वीक्ष्य अथापि यदि अस्माभिरपि यदि कृष्णविषयकभक्तिः न क्रियते चेत् पशोः अस्माकस्य च कः व्यत्यासः वयमपि पशुतुल्याः एव भवामः पशोः बुद्धिर्नास्ति अस्माकं भगवच्चिन्तनं कर्तुं बुद्धिर्वर्तते तथापि यदि न कुर्मः तर्हि पशोः अपि वयम् अत्यन्तम् अधमाः कुतः अधमाः पशोः बुद्धिर्नास्ति अतः न क्रियते चिन्तनम् अतः कृष्णभक्तिं न करोति पशुः अस्माकं बुद्धिरस्ति अथापि कृष्णस्य भक्तिं न कुर्मः चेत् पशोरपि वयम् अत्यन्तम् अधमाधमाः इति उच्यते कस्तु अनादृत्य परानुचिन्तां ऋते पशुत्वम् असतिं नाम युञ्जात् पश्यन् जनं पतितं वैतरण्यां स्वकर्मजान् परितापान् जुषाणं तदेव सम्यगुक्तम् अतः अस्य अभिप्रायः कः अतः एतद् अयं श्लोकः अस्मान् उद्दिश्य वदति दुर्लभं मानुषं जन्म भागवते उक्तं तथाप्यध्रुवमर्थदम्
दुर्लभं मानुषं जन्म मनुष्यजन्म अत्यन्तं दुर्लभं भवति यदा यदा अस्माकं मनुष्यजन्म उपलभ्यते तदानीं मनुष्यजन्मनः सार्थक्यं करणीयं सार्थकता कदा भवति इति चेत् यदा वयं श्रीकृष्णभक्तिं कुर्मः भगवतः उपासनां कुर्मः भगवन्नामसङ्कीर्तनादिकं कुर्मः तदैव इदं जीवनं सार्थकं भवति अन्यथा व्यर्थतां गच्छति इदं जीवनम् अतः विवेकी पुरुषः यदि अयं पशुः न भवति तर्हि अवश्यं सः श्रीकृष्णस्य भक्तिं कुर्यात् करोति यदि न करोति तर्हि अयं पशुरेव इति स्पष्टं भागवतम् इदानीम् अत्र वदति कस्त्वनादृत्य परानुचिन्ताम् ऋते पशुत्वम् असतीं नाम युञ्जात् पश्यन् जनं पतितं वैतरण्याम् स्वकर्मजान् परितापान् दुषाढम् अतः अत्र विशेषरूपेण वैतरणी शब्दार्थः विगततरणत्वात् वैतरणी इति उच्यते अर्थात् भागवते पंचमस्कंदे भागवते 21 नरकानां नामानि दत्तानि पंचमस्कंदे भागवते अन्तिमभागे यः जीवः अत्र मृतिं गच्छति मरणं गच्छति मरणानन्तरं तस्य जीवस्य यातनादेहः इति कश्चन सूक्ष्मदेहः आगच्छति तं सूक्ष्मदेहं सजीवं तं सूक्ष्मदेहं यमपटाः नयन्ति 21 नरकाः सन्ति तत्र किं किं कष्टं भवति इत्येतत् सर्वं तत्र सम्यक् लिखितमस्ति यदा इतः अस्माकं गृहात् यमपत्तनं प्रति गन्तुं एकवर्षम् आवश्यकं भवति एकस्मिन् वर्षे यदा यदा षण्मासाः भवेयुः सार्धषण्मासानन्तरं येनं जीवं यातनामयदेहविशिष्टं येनं जीवं स्वीकृत्य बलात् यमभटाः वैतरणीनद्यां पातयन्ति तत्र किं कष्टम् अनुभवति जीवः इत्येतत् सर्वं गरुडपुराणे उक्तं विशेषरूपेण धर्मकाण्डे गरुडपुराणे विशेषरूपेण 11 नरकानाम् उल्लेखः इत्यादिकं कृतं भागवतपुराणेपि पंचमस्कन्धभागवत अन्तिमभागे नरकानां वर्णनं कृतम् यः कोऽपि पुरुषः तदेव उच्यते सम्यक् शृणोतु यः कोऽपि पुरुषः मम मरणानन्तरं नरकवासः न भवेत् नाहं दुःखम् अनुभवितुं समर्थः मम किञ्चिदपि दुःखं मास्तु इति यदि इच्छा वर्तते तर्हि किं करणीयम् इति चेत् अतः षष्ठस्कन्धस्य प्रारम्भे अजामिल उपाख्यानं लिखितम् यदि अस्मिन् जन्मनि यदा कदापि कृष्ण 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 इति एकस्मिन् जन्मनि एकदैव इति भक्त्या भगवन्नाम संकीर्तनं कृतं स्यात् तर्हि
ಏಕವಿಂಶತಿ ನರಕಾಣಾಂ ದರ್ಶನಂ ಅಸ್ಮಾಕಂ ನ ಭವತಿ ಇತಿ ಉಕ್ತಂ ಭಾಗವತೆ. ಅತಃ ಏಕಾದಶ ನರಕಸ್ಯ ವೈತರಣೀ ನದ್ಯಾಶ್ಚ ತರಣಂ ಕಥಂ ಅತ್ಯಂತಂ ಸುಲಭೋಪಾಯಃ ವರ್ತತೆ ಭಕ್ತ್ಯಾ ಶ್ರೀಕೃಷ್ಣಸ್ಯ ನಾಮ ಸಂಕೀರ್ತನಂ. ಇದು ಏಕವಾರಂ ಕ್ರಿಯತೆ ಅಸ್ಮಾಕಂ ಜನ್ಮನಿ. ಕೃಷ್ಣಾಯ ನಬಾರದೆ ಶ್ರೀಕೃಷ್ಣನ ನೆನೆದರೆ ಕಷ್ಟವು ಪರಿಹಾರ. ಕೃಷ್ಣ ಕೃಷ್ಣ ಎನ್ನಬಾರದೆ. ಗಂಧವ ಪೂಸಿ ತಾಂಬೂಲವ ಮೇಯುವಾಗಲೊಮ್ಮೆ ಕೃಷ್ಣ ಎನ್ನಬಾರದೆ. ಒಳ್ಳೆ ಚೆಂದುಳ್ಳ ಹಾಸಿಗೆ ಮೇಲ್ಮಲಗುವಾಗಲೊಮ್ಮೆ ಕೃಷ್ಣ ಕೃಷ್ಣ ಎನ್ನಬಾರದೆ. ಮಕ್ಕಳು ಆಡಿಸುವಾಗ, ಮಡದಿಯೊಳಕ್ಕರದಿ ನಲಿವಾಗ, ಬಿಕ್ಕುವಾಗ, ಆಕಳಿಸುವಾಗ, ಅಕ್ಕರದಿ ನಲಿವಾಗ ದೇವಕ್ಕಿ ತನಯನ ನೆನದೊಳೆ ಸಿಕ್ಕನೋ ಯಮದೂತರಿಗೆ. ಯದಾ ಕದಾಪಿ ಭವತು ಪುತ್ರೈಃ ಸಾಕಂ ಯದಾ ಕ್ರೀಡಾ ಕ್ರಿಯತೆ ಕೃಷ್ಣ ಇತಿ ವದತು. ಮಕ್ಕಳಾಡಿಸುವಾಗ, ಮಡದಿಯೊಳಕ್ಕರದಿ ನಲಿವಾಗ, ಪತ್ನ್ಯಾ ಸಾಕಂ ಯದಿ ಪ್ರೇಮ ವಿಲಾಸ ಕ್ರಿಯತೆ ತದಾನಿಂ ಕೃಷ್ಣ ಕೃಷ್ಣ ಇತಿ ಏಕವಾರಂ ವದತು. ಬಿಕ್ಕುವಾಗ, ಆಕಳಿಸುವಾಗ, ಯದಾ ಕದಾಪಿ ಭವತು ಏಕವಾರಂ ಯದಿ ಕೃಷ್ಣ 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 ಇತಿ ಯದಿ ವದತಿ ತರ್ಹಿ ಸಿಕ್ಕನೋ ಯಮದೂತರಿಗೆ. ಯಮದೂತಾಃ ಏನಂ ನೈವ ಪಶ್ಯಂತಿ ಏನಂ ನ ಸಂಗೃಹ್ಣಂತಿ. ಅತಃ ಏಕವಾರಂ ಜನ್ಮನಿ ಶ್ರೀಕೃಷ್ಣಸ್ಯ ನಾಮ ಸಂಕೀರ್ತನಂ ಕರಣೀಯಂ ಇತಿ ಉಚ್ಯತೆ. ಕೃಷ್ಣೇತ್ಯಕ್ಷರದ್ವಯಂ. ಕೃಷ್ಣ ಇತಿ ಅಕ್ಷರದ್ವಯಂ. ಯೇ ಭಜಂತಿ ತೇ ತಾನ್ ನ ಆನಯದ್ವಂ ಇತ್ಯೇವ ಉಕ್ತವಾನ್. ಅತಃ ಶ್ರೀಕೃಷ್ಣಸ್ಯ ನಾಮೋಚ್ಚಾರಣಂ ಕರಣೀಯಂ ಇತಿ ಅತ್ರ ಉಕ್ತಂ. ಹರಯೇ ನಮಃ. ಹರೇ Hare ನಮಃ. Namaha. ಮಧುರಯಾಗಿರ ಒಲ್ಗುವಾಕ್ಯಯ ಬುದ್ಧ ಮನೋಜ್ಞೆಯ ಪುಷ್ಕರೇ ಕ್ಷಣ ವಿಧಿಕರೀರಿಮ ವೀರಮುಹ್ಯತಿ ಅಧರಸೀಧುನಾ ಆಪ್ಯಾಯಯಸ್ವನಃ. ತವ ಕಥಾಮೃತಂ ತಪ್ತಜೀವನಂ ಕವಿಭಿರೀಡಿತಂ ಕಲ್ಮಷಾಪಹಂ. ಶ್ರವಣಮಂಗಲಂ ಶ್ರೀಮದಾತತಂ ಭುವಿ ಗೃಣಂತಿ ತೇ ಭೂರಿದಾ ಜನಾಃ. ಜಯತಿ ತೇದಿಕಂ ಜನ್ಮನಾ ವ್ರಜಃ ಶಯತ ಇಂಧಿಧಾ. ಸಾಧು ತತ್ರ ಹಿ ದಯಿತದೃಶ್ಯತಾಂ ತ್ವಾಂ ದಿದೃಕ್ಷ್ಯತಾಂ ತ್ವಯಿ ಗತಾ ಸಭಃ ತ್ವಾಂ ವಿಚಿನ್ವತೆ. ಹರಯೇ ನಮಃ. ಹರೇ ನಮಃ. Hare Namaha.